शताब्दशकं सृष्टिभेदं मोक्षाब्धिराकं वैकुण्ठवर्तितबलोत भवत्प्रसादातम्बोजयोनिरसृजत् किल जीवदेगान् सत्तास्तूनि बुरूहमयानि तथा तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्यागृहास्ममिति रागविभोगभीतिः अज्ञाननवृत्तिमिति पञ्चविधां ससृष्ट्वा उत्तामतामसपदार्थविधानधूनः तेने त्वदीयशरणं स्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रभोकमुदितं प्रतिरुन्धतेस्तोष्य भ्रूमध्यतो जनी मृडो भवदेहदेशः नामानि मे कुरु पदानि च विरिञ्चेति आदौ रुरोध किल देव तेन स रुद्रनामा एकादशाह्वयतया च विभिन्तरूपं रुद्रं विदाय दयिता वनिताश्च तत्त्वा तावन्तयन्तत् च पदानि भवत्प्रवृण्णो प्राह प्रजाविरचनाय च सादरं तं रुद्रापि सृष्टभयदागृति रुद्रशङ्क सम्पूर्यमाणभुवनत्रयपीतचेताः मामा प्रजा सृज तपश्च मङ्गलायेति आचष्टतं कमलभूर्भवदीरिदात्मा तस्यातसर्करसिकस्य मरीचिरत्रि तत्राङ्गिरा कृतमुनि पुलस्त्यः जायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्मातिकान् अभिसृजन् अथ गर्दमञ्च वाणीं विदाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः उत्बोधितश्च विरराम तमो विर्मुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्या कुर्वन्निजानन गणाश्चतुराननासौ पुत्रेषु तेषु विनिधाय ससर्गवृत्तिम् अप्राणुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेहभजो विभज्य स्त्रीपुंसभावमजवत् मनुदत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयं त्वं मारुतपुराधिपरुन्धिरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।